विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः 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 भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च भूतात्मा परमात्मा च मुक्तानां परमार्गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः
नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः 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 स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः स्वयंभू
शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः स्वयंभूः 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 शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः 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 अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम्
अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणदप्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः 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 ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष्य कृतज्ञकृतिरात्मवान् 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 ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष्य कृतज्ञकृतिरात्मवान्
ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष्यकृतज्ञकृतिरात्मवान् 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 सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सुरेशः शरणम् शर्म विश्वरेता प्रजाभवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः